ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। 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 ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः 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 मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ
शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दो प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दो प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः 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 प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः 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 मन्दो प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि
तन्नो मन्दः प्रचोदयात्। ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। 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 ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो ॐ शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। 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 ॐ
शनिश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दो प्रचोदयात्।